श्रीगणेशाय नमः। अथ श्री ब्रह्मचारिणी स्तोत्रम्। ध्यानम्। दधानाकर पद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। अथ स्तोत्रम्। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृताम् बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवह्निक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां
डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनिक्षणां
चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिम अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवहन्निमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां
ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनिक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिम अकारां मरालोद्वहां मायां माधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां
प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृताम् बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवह्निक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिम अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं
मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमम्। भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकम्। कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदम्। दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम्। श्रीब्रह्मचारिणी देव्यार्पणमस्तु। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम्। उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः। नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम्। ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवह्निक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां
डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवह्निक्षणां
चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुरमुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिम अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुरविधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां
ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनिक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुरमुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिम अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधिस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां
प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेदितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृताम् बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवह्निक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिम अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं
मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमम्। भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकम्। कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदम्। दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधिस्तारकम्। श्रीब्रह्मचारिणी देव्यार्पणमस्तु। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम्। उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः। नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम्। ओजोदीप्तरवीन्दुवह्निमुखरा मोघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलप्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदं प्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुख अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहूमुखैस्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवह्निक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। मुक्ताहारमनोहरां मुनिजन अभीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। डाकिन्यादिभिरावृतां डमरुनि ध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां
डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां दम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायां माधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकं श्रीब्रह्मचारिणी देव्यार्पणमस्तु।